अथ सप्तदशः सर्गः। विभीषणशरणागतिनिवेदनम्। इत्युक्त्वा पुरुषं वाक्यं रावणं रावणानुजः आजगाममुहूर्तेन यत्र रामः स लक्ष्मणः। इत्युक्त्वा पुरुषं वाक्यं रावणं रावणानुजः आजगाममुहूर्तेन यत्र रामः स लक्ष्मणः। तं मेरुशिखराकारं दीप्तामिव शतह्रदां गगनस्थं महीस्तास्ते ददुशुर्वानराधिपाः। स हि मेघाचलप्रख्यो वज्रायुधसमप्रभः वरायुधधरो वीरो दिव्याभरणभूषितः। ये चाप्यनुचरास्तस्य चत्वारो भीमविक्रमाः तेऽपि वर्मायुधोपेता भूषणैश्च विभूषिताः। तमात्मपञ्चमं दृष्ट्वा सुग्रीवो वानराधिपः वानरैः स दुर्दर्शश्चिन्तयामास बुद्धिमान्। चिन्तयित्वा मुहूर्तन्तो वानरान् तानुवाचः हनुमत्प्रमुखान् सर्वान्निदं वचनमुत्तमम्। एष सर्वायुधोपेतश्चतुर्भेः स राक्षसैः राक्षस्योऽभ्येति पश्यध्वम् अस्मान् हन्तुं न संशयः। सुग्रीवस्य वचः श्रुत्वा सर्वे ते वानरोत्तमाः सालान्नुद्यम्य शैलांश्च इदं वचनमब्रुवन्। शीघ्रं व्याधिशनो राजन् वधायैषां दुरात्मनां निपतन्ति हता यावद्धरण्यामल्पतेजसः। तेषां सम्भाषमाणानाम् अन्योन्यं स विभीषणः उत्तरं तीरमासाद्य कस्थ एव व्यतिष्ठताम्। उवाच च महाप्राज्ञः स्वरेण महता महान् सुग्रीवं तांश्च सम्प्रेक्ष्य सर्वान् वानरयूथपान्। रावणो नाम दुर्वृत्तो राक्षसो राक्षसेश्वरः तस्याहमनुजो भ्राता विभीषण इति श्रुतः। तेन सीता जनस्थानाद्धृता हत्वा जटायुषं वृद्धा च विवशादीना राक्षसीभिः सुरक्षिता। तमहं हेतुभिर्वाक्यै विविधैश्च निदर्शयम् साधु निर्यात्यतां सीतां रामायेति पुनः पुनः। स च न प्रतिजग्राह रावणः कालचोदितः उच्यमानं हितं वाक्यं विपरीत इवौषधम्। सोऽहं परिषितस्तेन दासवच्चावमानितः त्यक्त्वा पुत्रां च दारांश्च राघवं शरणं गतः। सर्वलोकशरण्याय राघवाय महात्मने निवेदयत मां क्षिप्रं विभीषणमुपस्थितम्। एतत्तु वचनं श्रुत्वा सुग्रीवो लघुविक्रमः लक्ष्मणस्याग्रतो रामं संरब्धमिदमब्रवीत्। रावणस्यानुजो भ्राता विभीषण इति श्रुतः चतुर्भिः स रक्षोभिः भवन्तं शरणं गतः। मन्त्रे व्यूहे नये चारे युक्तो भवितुमर्हसि वानराणाञ्च भद्रन्ते परेशाञ्च परन्तपाम्। अन्तर्धानगताख्येते
राक्षसाः कामरूपिणः शूराश्च निकृतज्ञाश्च तेषु जातो न विश्वसेत् प्रणिधिराक्षसेन्द्रस्य रावणस्य भवेदयम् अनुप्रविश्य सोऽस्मासु भेदं कुर्यान्न संशयः अथवा स्वयमेवैषा छिद्रमासाद्य बुद्धिमान् अनुप्रविश्य विश्वस्ते कदाचित् प्रहरेदपि मित्राटविबलं चैव मौलं भृत्य बलं तथा सर्वमेतद्बलं ग्राह्यं वर्जयित्वा द्विषद्बलम् प्रकृत्या राक्षसोऽप्येषां भ्राता मित्रस्य वै प्रभो आगतश्च रिपोः पक्षात् कथमस्मिन् हि विश्वसेत् रावणेन प्रणिहितं तमवेहि विभीषणं तस्याहं निग्रहं मन्ये क्षमं क्षमवतां वराम् राक्षसो जिह्मया बुद्ध्या सन्दिष्टोऽयमुपस्थितः प्रहर्तं माययाच्छन्नो विश्वस्ते त्वयि राघवाम् प्रविष्टः शत्रुसैन्यं हि प्राज्ञः शत्रुरतर्कितः निहन्यादन्तरं लब्ध्वा उलूकैव वायसान् वध्यतामेष दण्डेन तीव्रेण सचिवैः सह रावणस्य नृशंसस्य भ्राता हेषविभीषणः एवमुक्त्वा तु तं रामं संरब्धो वाहिनीपतिः वाक्यज्ञो वाक्यकुशलं ततो मौनमुपागमत् सुग्रीवस्य तु तद्वाक्यं श्रुत्वा रामो महायशाः समीपस्थानुवाचेदं हनुमत्प्रमुखान् हरीन् यदुक्तं कपिराजेन रावणावरजं प्रति वाक्यं हेतुमदर्थ्यं च भवद्भिरपि तच्छ्रुतम् सुहृदाभर्तकृच्छ्रेषु युक्तं बुद्धिमता सता समर्थेनापि सन्देष्टुं शाश्वतीं भूतिमिच्छता इत्येवं परिपृष्टास्ते स्वं स्वं मतमतन्द्रिताः सोपचारं तदा राममूचुर्हितचिकीर्षवः अज्ञातं नास्ति ते किञ्चित् त्रिषु लोकेषु राघवाम् आत्मानं सूचयन् राम पृच्छस्यस्मान् सुहृत्तयाम् त्वं हि सत्यव्रतः शूरो धार्मिको दृढविक्रमः परीक्षकारी स्मृतिमान् निसृतात्मा सुहृत्सु च तस्मादैकैकशस्तावद्ब्रुवन्तु सचिवास्तवां हेतुतो मतिसम्पन्नाः समर्थाश्च पुनः पुनः इत्युक्ते राघवायाथा मतिमान् अंगदोऽग्रतः विभीषणपरीक्षार्थमुवाच वचनं हरिः शत्रोः सकाशात् सम्प्राप्तः सर्वथा शङ्क्य एव हि विश्वासयोग्यः सहसा न कर्तव्यो विभीषणः छादयित्वात्मभावं हि चरन्ति शठबुद्धयः प्रहरन्ति चरन्द्रेषु सोऽनर्थः सुमहान् भवेत् अर्थानर्थौ विनिश्चित्य व्यवसायं भजेतः गुणतः संग्रहं कुर्यात् दोषतस्तु विसर्जयेत् यदि दोषो महान् तस्मिन् त्यजतामविशङ्कितं गुणान् वापि बहून् ज्ञात्वा
संग्रहः क्रियतां नृपाम् शरभस्त्वतनिश्चित्यां सार्थं वचनमब्रवीत् क्षिप्रमस्मिन्नरव्याघ्रं चारः प्रतिविधीयताम् प्रणिधाय हि चारेण यथावत् सूक्ष्मबुद्धिनां परीक्ष्य च ततः कार्यो यथा न्यायं परिग्रहः जाम्बुवांस्ततः सम्प्रेक्ष्य शास्त्रबुद्ध्या विचक्षणः वाक्यं विज्ञापयामास गुणवद्दोषवर्जितम् बद्धवैराच्यशापाच्च राक्षसेन्द्राद्विभीषणः आदेशकाले सम्प्राप्तः सर्वथा शङ्क्यतामयम् ततो मैन्दस्तु सम्प्रेक्ष्य नयापनयकोविदः वाक्यं वचनसम्पन्नो बभाषे हेतुमत्तरम् वचनं नाम तस्यैषां रावणस्य विभीषणः पृच्छतां मधुरेणायं शनैर्नरवरेश्वराम् भावमस्य तु विज्ञायां ततस्तत्त्वं करिष्यसि यदि दुष्टो न दुष्टो वा बुद्धिपूर्वं नरर्षभाम् अत संस्कारसम्पन्नो हनूमान् सचिवोत्तमः उवाच वचनं श्लग्नाम् अर्थवन् मधुरं लघु न भवन्तं अतिश्रेष्ठं समर्थं वदतां वरम् अतिशाययितुं शक्तो बृहस्पतिरपि ब्रुवन् न वादान्नापि संघर्षान्नाधिक्यान्न च कामतः वक्ष्यामि वचनं राजन् यथार्थं रामगौरवात् अर्थानर्थनिमित्तं हि यदुक्तं सचिवैस्तवां तत्र दोषं प्रपश्यामि क्रिया न क्युपपद्यते ऋते नियोगात् सामर्थ्यम् अवबोद्धुं न शक्यते सहसा विनियोगो हि दोषवान् प्रतिभाति माम् चारप्रणिहितं युक्तं यदुक्तं सचिवैस्तवाम् अर्थस्यात् सम्भवात् तत्र कारणं नोपपद्यते आदेशकाले सम्प्राप्ताम् इत्ययं यद्विभीषणः विवक्षा तत्र मेस्तीयं तां निबोध एतामति स एष देशः कालश्च भवतीति यथा तथां पुरुषात् पुरुषं प्राप्य तथा दोषगुणावपि द्यौरात्म्यं रावणे दृष्ट्वा विक्रमं च तथा त्वयि युक्तमागमनं तस्यां सदृशं तस्य बुद्धितः अज्ञातरूपैः पुरुषैः स राजन् पृच्छतामिति यदुक्तमत्र मे प्रेक्षां काचिदस्ति समीक्षिता पृच्छमानो विशङ्केतां सहसा बुद्धिमान् वचः तत्र मित्रं प्रदुष्येतां मिथ्या पृष्टं सुखागतम् अशक्यः सहसा राजन् भावो वेत्तं परस्य वै अन्तःस्वभावै गीतैस्तैर्नैपुण्यं पश्यता भृशम् न त्वस्य ब्रुवतो जातो लक्ष्यते दुष्टभावतां प्रसन्नं वदनं चापि तस्मान्मे नास्ति संशयः अशङ्कितमतिः स्वस्थो न शठः परिसर्पति न चास्य दुष्टा वाक् चापि तस्मान्नास्तीह संशयः आकारश्चाद्यमानोऽपि न शक्यो विनिगूहितुं बलाद्धि विवृणोत्येव
भावमन्तर्गतं नृणाम् देशकालोपपन्नं च कार्यं कार्यविदां वरां सफलं कुरुते क्षिप्रं प्रयोगेणाभिसंहितम् उद्योगं तव सम्प्रेक्ष्य मिथ्यावृत्तं च रावणं वालिनश्च वधं कृत्वा सुग्रीवं चाभिषेचितं राज्यं प्रार्थयमानश्च बुद्धिपूर्वमिहागतः एतावत्तु पुरस्कृत्य युज्यते त्वस्य संग्रहः यथा शक्तिमयोक्तं तु राक्षसस्यार्जवं प्रति त्वं प्रमाणं तु शेषस्य श्रुत्वा बुद्धिमतां वरां यथा शक्तिमयोक्तं तु राक्षसस्यार्जवं प्रति त्वं प्रमाणं तु शेषस्य श्रुत्वा बुद्धिमतां वरा। इति श्रीमद् रामायणे युद्धकाण्डे 17 सर्गः श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्र परब्रह्मणे नमः। ओम।